तत्त्वे सदा लीनो रामकृष्ण समाज्ञया यो धर्मस्थापनरतो वीरेशं तं नमाम्यहम् वीरेशं तं नमाम्यहम्। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। तस्यापत्यम् इति सूत्रे दलप्रयोजन कथनावसरे प्रथमात् किम् इति आरब्धम्। समर्थानां प्रथमाद्वा इति अधिकारसूत्रात् प्राप्तस्य प्रथमादिति पदस्य तस्यापत्यम् इत्यादिषु सूत्रेषु किं प्रयोजनम् इति तत्र दलप्रयोजन कथनावसरे प्रश्नः क्रियते। प्रथमात् किम् अपत्यवाचकात् षष्ठ्यर्थे माभूत्। अपत्यवाचक शब्दात् षष्ठ्यर्थे प्रत्ययः माभूत्। इदानीं षष्ठ्यन्तात् अपत्यार्थे प्रत्ययो भवति तस्यापत्यमिति सूत्रेण। वस्तुतः यदि प्रथमात् इति न वदामः तर्हि अपत्यवाचक शब्दादपि तस्य इति षष्ठ्यर्थे प्रत्ययः स्यात्। यथा वयम् उपगोः अपत्यम् इति वदामः, अपत्यम् अस्य देवदत्तस्य उपगुः अस्य देवदत्तस्य एवं रूपेण तत्र प्रथमादपि उपगुशब्दात् तत्र देवदत्तार्थे षष्ठ्यर्थे प्रत्ययः स्यात्। तस्मिन् विषये उच्यते बालमनोरमायाम् अपत्यवाचकादिति उपगुः अपत्यम् अस्य देवदत्तस्य इत्यर्थे औपगवः देवदत्तः इति माभूदित्यर्थः। उपगुः अपत्यम् अस्य देवदत्तस्य इत्यर्थे औपगवः देवदत्तः इति माभूदित्यर्थः। यदि प्रथमादिति नास्ति तर्हि प्रथमार्थे तत्र प्रत्ययः नास्ति, षष्ठ्यर्थेपि प्रत्ययो भवितुमर्हति अपत्यवाचकात् शब्दात्। अत्र अपत्यवाचकशब्दः उपगुः। उपगुः अपत्यम् नाम इदानीम् उपगुः एव अपत्यमस्ति अस्य देवदत्तस्य, नाम अस्य देवदत्तस्य अपत्यम् उपगुः अस्ति। तर्हि अस्य देवदत्तस्य इति षष्ठ्यर्थे इदानीम् उपगुशब्दादपि अपत्यवाचकात् अण्प्रत्ययः स्यात्, तदा औपगवः देवदत्तः इति स्यात्। वस्तुतः उपगोः अपत्यम् औपगवः इति आवश्यकम्। इदानीं देवदत्तस्य तस्य अपत्यम् उपगुः इति उपगु अपत्यम् इत्यर्थे तत्र उपगु इति अपत्यवाचकात् उपगुशब्दात् देवदत्तस्य इति षष्ठ्यर्थे प्रत्ययः स्यात्।
यतोहि प्रथमादिति नास्ति, अतः अपत्यवाचकादपि उपगुशब्दात् षष्ठ्यर्थे प्रत्यये औपगवः देवदत्तः इति स्यात् तन्माभूत्। तदर्थं तत्र प्रथमादिति उक्तम्। प्रथमादिति उक्तं चेत् सूत्रे यत् प्रथमान्तं यत् प्रथमोच्चारितं पदमस्ति, सूत्रे यत् प्रथमोच्चारितं पदमस्ति तस्मादेव प्रत्ययो भवति अपत्यार्थे इति। उपगोः अपत्यम् इत्यर्थे उपगु इति षष्ठ्यन्तादेव अपत्यार्थे तद्धितप्रत्ययो भवति इति तत्र अभीप्सितं सिद्ध्यति। तदेव उच्यते प्रथमादित्युक्तौ तु तस्यापत्यमिति सूत्रे षष्ठ्यन्तस्यैव प्रथमोच्चारितत्वात् उपगुरिति प्रथमान्तात् न भवति। अतः उपगुः अपत्यम् इति अपत्यवाचकात् उपगुशब्दात् षष्ठ्यर्थे प्रत्ययो न भवति, अपि तु षष्ठ्यन्तात् प्रथमोच्चारितात् उपगुशब्दात् अपत्यार्थे प्रत्ययो भवति इति उपगोः अपत्यम् औपगवः इति सिद्ध्यति। प्रथमादिति नास्ति चेदपि औपगवः इति सिद्ध्यत्येव, परन्तु अर्थः भिद्यति। अर्थः भिद्यते तत्र उपगुः अपत्यम् अस्य इति षष्ठ्यर्थे प्रत्यये औपगवः देवदत्तः इति तत्र अर्थः विद्यते। उपगोः अपत्यमित्यर्थे तत्र उपगुः पिता भवति अथवा पितामहो भवति, तत्र अपत्यार्थे प्रत्ययो भवति इति ईप्सितं सिद्ध्यति। अतः प्रथमादिति कथनेन प्रथमोच्चारितादेव सूत्रे षष्ठ्यन्तात् अपत्यादिषु अर्थेषु प्रत्ययो भवेदिति तात्पर्यम्। एवमेव तत्त्वबोधिन्यां तस्यापत्यम् इत्यत्र निर्दिष्टपदद्वयमध्ये तस्य अपत्यम् इति पदद्वयं निर्दिष्टं, तत्र प्राथमिकमेव प्रकृतिसमर्थकम्। तत्र प्रथमोच्चारितं पदमेदस्ति तस्य इति तदेव प्रकृतिसमर्थकं, नाम प्रकृतिवाचकशब्दः, नाम तत्र षष्ठ्यन्तात् इति वदामः खलु, तर्हि तस्य अपत्यमिति सूत्रे तस्य इत्येव प्रथमं पदमस्ति। अतः स्वाभाविकतया प्रकृतिः षष्ठ्यन्तायो भवति, षष्ठ्यन्तं प्रातिपदिकमेव तत्र प्रकृतिसमर्थकं भवति, न तु अपत्यमिति। यतोहि तस्य अपत्यमिति खलु, तस्य इति तस्यापत्यमिति सूत्रे तस्य इति षष्ठ्यन्तं पदं प्रथमोच्चारितम्, अतः स्वाभाविकतया तस्मादेव अपत्यार्थे प्रत्ययो भवति। अतः पुनः प्रथमादिति आवश्यकं वा इति तत्र विचारः। तथा च प्रकृत्याकाङ्क्षायां तदेव गृहीष्यते। इदानीं तस्य अपत्यम् इति उक्तं, तर्हि तत्र प्रकृतिः का इति चेत् प्रथमोच्चारितं यदस्ति षष्ठ्यन्तं तदेव प्रातिपदिकं प्रकृतिः भवति। अतः एवं सिद्धे इष्टार्थे सिद्धे प्रथमादिति किमर्थम्, प्रथमादितिपदेन किं प्रयोजनम् इति प्रश्नस्य आशयः। नाम इति तत्र तत्त्वबोधिन्याम् उच्यते प्रथमादितिपदाभावेपि तस्य अपत्यम् इति कथनेन प्रकृतिः का इति आकाङ्क्षा भवति। प्रकृतिः तु तत्र तस्य अपत्यमित्यत्र प्रथमोच्चारितं पदं षष्ठ्यन्तमस्ति, तर्हि तस्मादेव षष्ठ्यन्तात् प्रातिपदिकात् समर्थात् प्रत्ययो भवति अपत्यार्थे इति सिद्ध्यत्येव। अपत्यं तस्य इति सूत्रं नास्ति खलु, तस्यापत्यम् इति सूत्रमस्ति। अतः तत्सूत्रसामर्थ्यादेव अथवा तत्सूत्रक्रमादेव प्रकृतिः का इति आकाङ्क्षायां षष्ठ्यन्तमेव प्रातिपदिकं प्रकृतित्वेन ग्रहीष्यते। अतः प्रथमादिति पदाभावेपि सूत्रे प्रथमोच्चारितात् षष्ठ्यन्तात् प्रातिपदिकादेव
अपत्यार्थे तदिह प्रत्ययो भवति। अतः प्रथमादिति किमर्थम् इति प्रश्नस्य आशयः इति उक्तम्। तर्हि अग्रे उच्यते तत्त्वबोधिन्याम् अपत्यवाचकादिति यदि प्रथमादिति नास्ति तर्हि सूत्रमस्तु तस्यापत्यमिति, परन्तु अपत्यं तस्य इत्यपि अर्थः वक्तुं शक्यते। सूत्रं भवतु नाम तस्यापत्यमिति, यतोहि सूत्ररचनावसरे कश्चन क्रमः आदर्तव्यो भवति पाणिनिना, तस्यापत्यमिति तेन उक्तम्। तत्र तस्यापत्यमिति क्रमः उक्तः इति कारणेन तथैव भवेदिति नास्ति खलु। अपत्यं तस्य इत्यपि संस्कृते वक्तुं शक्यते। अतः सूत्रे यथा उक्तमस्ति तथैव व्यवहारे विग्रहः अपि करणीयः, अर्थः अपि वक्तव्यः इति अस्ति वा? नास्ति एव। रामः ग्रामं गच्छति, गच्छति रामः ग्रामम्, एवं रूपेण वक्तुं शक्यते। तद्वदत्रापि तस्यापत्यम् इति सूत्रमस्ति, परन्तु तस्य अपत्यम् इत्यपि वक्तुं शक्यते, अपत्यं तस्य इत्यपि वक्तुं शक्यते खलु। अतः तत्र संस्कृते कथमपि व्यवहारः भवति। अपत्यं तस्य तस्यापत्यमिति उभयथापि विग्रहः कर्तुं शक्यते। अतः उच्यते तस्यापत्यमित्यादिना विहितः प्रत्ययः यथा षष्ठ्यन्त उपग्वादिशब्दाद् अभ्युपगम्यते। यथा तस्यापत्यमित्यादिना विहितः प्रत्ययः अणादिप्रत्ययः यथा षष्ठ्यन्तात् उपगु इति प्रातिपदिकात् अभ्युपगम्यते, तथैव अपत्यवाचकदेवदत्तादिशब्दात् प्रत्ययो भवतु इति शङ्कापि भवेत्, इति शङ्कापि स्यात्। यथा तस्य अपत्यम् इत्यर्थे षष्ठ्यन्तात् अपत्यार्थे तद्धितप्रत्ययो भवति, तद्वदेव अपत्यवाचकात् षष्ठ्यर्थेऽपि प्रत्ययो भवतु। यतोहि सूत्रं सूत्रं तु तस्यापत्यमिति अस्ति, परन्तु सूत्रार्थकथनावसरे तस्यापत्यमिति अपि वक्तुं शक्यते, अपत्यं तस्य इत्यपि वक्तुं शक्यते। अतः अपत्यवाचकादपि तद्धितप्रत्ययः भवेत्। तद्वारणार्थं प्रथमाद् ग्रहणमावश्यकमिति भावः। अतः तस्यापत्यम् इति षष्ठ्यन्तात् प्रत्ययः भवत्येव, तेन सह अपत्यवाचकादपि षष्ठ्यर्थे प्रत्ययः वारयितुं न शक्यः। तद्वारणार्थमेव प्रथमादिति आवश्यकमिति भावः इति तत्त्वबोधिन्याम् इतोपि किञ्चित् अग्रे गत्वा तत्र व्याख्याकारेण उच्यते। अतः तत्र प्रथमादिति किमर्थम् इति चेत् तस्य अपत्यमिति विग्रहे तु क्लेशः नास्ति, परन्तु अपत्यं तस्य इति कश्चित् विग्रहं करोति चेत् तर्हि अपत्यवाचकात् षष्ठ्यर्थे प्रत्ययो भवति वा इति शङ्का स्यात्। तद्वारणार्थमेव अत्र प्रथमादितिग्रहणम् आवश्यकं, येन सूत्रे यत् प्रथमोच्चारितं पदं तस्मादेव अपत्यादिषु अर्थेषु प्रत्ययो भवति, अपत्यार्थे प्रत्ययो भवति इति निर्णयः सिद्ध्यते, निर्णयः भवति। अन्यथा तस्यापत्यमिति षष्ठ्यन्तादपि अपत्यार्थे प्रत्ययः स्यात्, अथवा अपत्यवाचकादपि षष्ठ्यर्थे प्रत्ययः स्यात् इति एवं रूपेण विप्रतिपत्तिः भवितुमर्हति। तन्निमित्तं तत्र प्रथमादिति कथनेन सूत्रे प्रथमोच्चारितादेव पदात् अपत्यार्थे प्रत्ययो भवति इति निर्णयः सिद्ध्यति, तेन शङ्कायाः तत्र अवसरः एव न भवति इति। पुनः तत्र आशङ्कते ननु उपगोरपत्यमिति विग्रहवाक्ये अपत्यवाचकस्य अप्राथम्येऽपि अपत्यमुपगोः इति वाक्ये प्राथम्यात् स्यादेव अपत्यवाचकात् प्रत्ययः इति चेद्मैवम् उपगोः अपत्यमिति विग्रहवाक्ये उपगोः अपत्यम् इति विग्रहवाक्ये अपत्यवाचकस्य अप्राथम्येऽपि अपत्यवाचकस्य शब्दस्य अप्राथम्येऽपि तत्र प्राथम्यं नास्ति, अप्राथम्येऽपि अपत्यमुपगोः इति विपरीतं क्रियते। उपगोः अपत्यम् इति विग्रहः नास्ति, अपत्यमुपगोः इति विग्रहवाक्ये तत्र अपत्यशब्दस्य प्राथम्यात् स्यादेव अपत्यवाचकात् प्रत्ययः। तर्हि तदेव उच्यते उपगोः अपत्यमित्यर्थे औपगवः इति इष्टमेव, एवमेव अपत्यमुपगोः
इति यदि विग्रहः क्रियते तदा तु उपगुशब्दस्य प्राथम्यमस्ति, अपत्यशब्दस्य प्राथम्यमस्ति। अतः अपत्यवाचकात् उपगोः इति षष्ठ्यर्थे प्रत्ययः स्यात् खलु इति चेत् एवं न वक्तव्यं। लक्षणापेक्षं प्राथम्यं नियतत्वाद् अत्र आश्रीयते, न तु विग्रहापेक्षम् अनियतम्। अत्र लक्षणापेक्षं प्राथम्यं नियतत्वात् अस्मिन् सूत्रे अथवा अस्मिन् विषये आश्रीयते। नाम अत्र तस्यापत्यमित्यादिषु सूत्रेषु प्राथम्यं किम् अपेक्षते, किं स्वीक्रियते इत्युक्ते लक्षणापेक्षमेव प्राथम्यं स्वीक्रियते। नाम सूत्रापेक्षमेव प्राथम्यं स्वीक्रियते। नाम सूत्रे यत् प्रथमोच्चारितं पदमस्ति तदेव स्वीक्रियते, न तु उदाहरणस्थं, न तु लौकिकविग्रहवाक्यस्थं प्राथम्यं, यतोहि तस्य अनियतत्वात्। लौकिकविग्रहवाक्ये यत् प्रथमोच्चारितं पदं भवति तद् अनियतं। कथम् उपगोः अपत्यम् इत्यपि वक्तुं शक्नुमः, अपत्यम् उपगोः इत्यपि वक्तुं शक्नुमः, परन्तु सूत्रं तथा वक्तुं न शक्नुमः। तस्यापत्यम् इत्येव सूत्रं, कदापि अपत्यं तस्य इति सूत्रं नैव भवितुमर्हति। अतः तत्र सूत्रापेक्षमेव प्राथम्यं स्वीकरणीयं भवति, यतोहि तद् नियतमस्ति, तद् निश्चितमस्ति, तद् नित्यमस्ति, तत् कदापि इतस्ततः न भवति। सूत्रे यत् प्रथमोच्चारितं पदम् इत्युक्ते तस्य इत्येव, तत् कदापि अपत्यं तस्य इति सूत्रं नैव भवति। परन्तु लौकिकविग्रहे वाक्ये तु उपगोः अपत्यम् इत्यपि भवति, अपत्यमुपगोः इत्यपि वक्तुं शक्यते। लौकिकविग्रहवाक्ये नियमः नास्ति, तत्र उपगोः इत्येव प्रथमं भवेत्, अपत्यमिति अनन्तरं भवेत्, अथवा अपत्यमिति पूर्वं भवेत्, उपगोः इति अनन्तरं भवेत्। एवं रूपेण तत्र लौकिकविग्रहवाक्ये तु निश्चयः न शक्यते। अतः किमुक्तं, लक्षणापेक्षमेव प्राथम्यं स्वीकरणीयं, यतोहि तद् नियतमस्ति। अतः विग्रहापेक्षं प्राथम्यं नैव स्वीकरणीयं, यतोहि तद् अनियतमस्ति इति तात्पर्यम्। अवगतं? तत्र प्रथमादिति दलप्रयोजनस्य विचारः सम्पन्नः। कोऽपि प्रश्नः अस्ति अत्र? अवगतं महोदय। इदानीम् अग्रे विचारः क्रियते, वाग्ग्रहणाद्वाक्यमपि इति। वाग्ग्रहण समर्थानां प्रथमाद् वा, नाम विकल्पेन अणादिप्रत्ययाः भवन्ति इति। तत्र वाग्ग्रहणं किमर्थम् इति चेत्, वाक्यमपि केवलं तत्र तद्धितान्तप्रयोगः एव नास्ति, अपि तु यद् लौकिकविग्रहवाक्यम् अस्माभिः उक्तं तद्वाक्यमपि वक्तुं शक्यते। नो चेत् तद्धितप्रत्ययः नित्यः स्यात्। समर्थानां प्रथमात् इति केवलं वदामः तर्हि अवश्यं तद्धितप्रत्ययः नित्यो भवेत्। नित्यः भवति चेत् उपगोः अपत्यम् औपगवः, औपगवः इत्येव भवेत्, उपगोः अपत्यम् इति वक्तुमेव न शक्येत। उपगोः अपत्यम् आगच्छति इति तत्र वाक्यमेव वक्तुं न शक्नुमः, औपगवः आगच्छति इत्येव वक्तव्यं भवेत्। अतः वाग्ग्रहणात् तद्धितप्रत्ययः विकल्पेन भवति। प्रत्ययो भवति चेत् औपगवः, न भवति चेत् उपगोः अपत्यम् इत्यपि वक्तुं शक्यते इति तस्य आशयः। तदेव उच्यते। इदानीं बालमनोरमायां वाग्ग्रहणाद्वाक्यमपि, वाग्ग्रहणाद्वाक्यमपि इति, वाग्ग्रहणाभावे हि तद्धितस्य नित्यत्वात् उपगोः अपत्यमिति वाक्यं न स्यादिति भावः। वाग्ग्रहणाभावे हि, यदि वा इति शब्दः नास्ति तर्हि तद्धितस्य नित्यत्वात्, तद्धितप्रत्ययः नित्यो भवति, नित्यः भवति चेत् उपगोः अपत्यमिति वाक्यं न स्यात्, केवलम् औपगवः इत्येव रूपं स्यात् इति। ननु उपग्वपत्यमिति
ओके, अयं विचारः अग्रिमः अस्ति। इदानीं तत्त्वबोधिन्याम् इतोपि विचारः अस्ति प्रथमादित्यस्यैव, तद् अग्रे इदानीम् उद्दिश्यामि। षष्ठ्यर्थे मा भूदिति अयमर्थः। तत्त्वबोधिन्यां तत्र अयमाशयः प्रकटीकृतः। यथा इन्द्रो देवता अस्य हविषः इति ऐन्द्रं हविः इति प्रथमान्तात् प्रत्ययो भवति, सास्य देवता इत्यधिकारे इन्द्रः देवता अस्य इति तत्र प्रथमान्तादेव इन्द्रशब्दात् प्रातिपदिकात् अण्प्रत्ययो भवति, ऐन्द्रं हविः इति रूपं सिद्ध्यति। तद्वत् उपगुः अपत्यमस्य देवदत्तस्य इति उपगु इति अपत्यवाचकात् षष्ठ्यर्थे देवदत्तस्य अस्य इति अण्प्रत्यये औपगवः देवदत्तः। एवमेव देवदत्तः अपत्यमस्य उपगोः, देवदत्तः अपत्यम् अस्य उपगोः इति देवदत्तशब्दात् अपत्यवाचकादपि प्रत्यये, नाम अतैन् इति इन् प्रत्यये दैवदत्तिः उपगुः, दैवदत्तिः उपगुः इत्यपि रूपं स्यात्, तन्मा भूत्। नाम उपगुः अपत्यमस्य देवदत्तस्य इति षष्ठ्यर्थे प्रत्यये औपगवो देवदत्तः इति स्यात्। एवमेव देवदत्तः अपत्यम् अस्य उपगोः, तदा देवदत्तशब्दादपि तत्र इन् प्रत्ययः स्यात्, अतः तन्माभूत्। तन्निमित्तं तत्र प्रथमा इति उक्तम्। सूत्रे प्रथमोच्चारितात् पदादेव अथवा प्रातिपदिकादेव अपत्यप्रत्ययो भवति इति। एतच्च कैयटे स्पष्टम्, अस्मिन् सूत्रे कैयटे स्पष्टमस्ति। ननु अपवादत्वात् तद्धितः समासं नित्यं बाधेत इति सः इदानीम् अग्रिमविचारः। बालमनोरमाम् अवलोकयामः। ननु उपग्वपत्यमिति कथं षष्ठी समासः। अस्तु, इदानीं प्रथमादिति विचारः समाप्तः। वाग्ग्रहणाद् वाक्यमपि इति तत्र विचारः अपि समाप्तः। अग्रिमविचारः अस्ति दैवयज्ञेति सूत्रात् अन्यतरस्यां ग्रहणानुवृत्तेः समासोऽपि। नाम इदानीं तत्र रूपत्रयं भवति। औपगवः इति तद्धितप्रत्यये रूपं, तद्धितप्रत्ययाभावे उपगोः अपत्यमिति विग्रहवाक्यं, नाम लौकिकवाक्यं। तत्रापि उपगोः अपत्यमिति षष्ठी सूत्रेण समासे उपग्वपत्यम्, एवं रूपेण उपगोः अपत्यमित्यर्थे रूपत्रयं तत्र इष्टमस्ति, उदाहरणत्रयम् इष्टमस्ति। तत्र उपगोः अपत्यम् इति षष्ठी समासः कथं भवति? यतोहि उपग्वपत्यमिति कथं षष्ठी समासः? तद्धितानां समासापवादत्वात्। समासानाम् अपवादत्वेनैव तद्धितानां प्रवृत्तिः खलु। तर्हि समासं बाधित्वा तत्र तद्धितानां प्रवृत्तौ औपगवः इति स्यात्। तदभावे उपगोः अपत्यमिति लौकिकविग्रहं स्यात्, विग्रहवाक्यं स्यात्। उपग्वपत्यमिति समासः कथं भवति? यतोहि समासं बाधित्वैव तद्धितप्रत्ययो भवति। तद्धितप्रत्ययः भवति चेत् पुनः समासः कथम् इति प्रश्नः। तर्हि उच्यते न च तद्धितानां पाक्षिकत्वात् तदभावपक्षे षष्ठी समासः निर्बाधः इति वाच्यम्। इदानीं पृच्छति, समर्थानां प्रथमाद्वा इति उक्तं खलु। तत्र वा इति अस्ति, विकल्पेन तद्धितप्रत्ययः भवति। तद्धितप्रत्ययः भवति चेत् औपगवः, न भवति चेत् तत्र विग्रहवाक्यमपि भवितुं शक्यते, समासः अपि भवितुं शक्यते खलु। तदेव उच्यते तद्धितानां पाक्षिकत्वात्, यतोहि वा इति अस्ति विकल्पेन इति अस्ति, अतः पाक्षिकत्वात् तदभावपक्षे, नाम तद्धितप्रत्ययानाम् अभावपक्षे षष्ठी समासः भवितुं शक्यते खलु। तद्धितप्रत्ययः भवति चेत् औपगवः, न भवति चेत्
उपगोः अपत्यम् उपग्वपत्यम् इति समासः अपि कर्तुं शक्यते खलु इति चेत् उच्यते तत्र पारे मध्ये षष्ठ्या वा इति सूत्रे वाग्ग्रहणेन अयं विषयः ज्ञापितः। कः विषयः इत्युक्ते अपवादेन मुक्ते उत्सर्गो न प्रवर्तते। अपवादेन यदि उत्सर्गः मुक्तः तर्हि पुनः सः उत्सर्गः न प्रवर्तते इति। इदानीं समासः वा तद्धितः वा इति चेत् समासं बाधित्वा तद्धितः प्रवृत्तः। इदानीं तद्धितः विकल्पश्चेदपि पुनः समासस्य प्रवृत्तिर्न भवति। यतोहि अपवादेन मुक्ते उत्सर्गे पुनः उत्सर्गः न प्रवर्तते। यतोहि तद्धितप्रत्ययः अपवादः, सः अपवादः उत्सर्गं समासं बाधते। एकवारं सः समासः तद्धितेन बाधितश्चेत् पुनः तत्र समासस्य प्रवृत्तिर्न भवति यदि विकल्पः अस्ति चेदपि इति आशयः। तत् कथम् इत्युक्ते पारे मध्ये षष्ठ्या वा इति तत्रापि वाग्ग्रहणमुक्तं। तेन वाग्ग्रहणेन अयं विषयः ज्ञाप्यते। एकवारम् अपवादेन उत्सर्गः बाधितश्चेत् पुनः तत्र उत्सर्गः कर्तुं नैव शक्यते। तर्हि किं करणीयम्? वस्तुतः उपगोः पत्यम् उपग्वपत्यम् इति षष्ठी समासः अपि साधनीयो वर्तते। तर्हि कथं शक्यते इति चेत् उच्यते दैवयज्ञेति सूत्रात् अन्यतरस्यां ग्रहणानुवृत्तेः। तस्मात् सूत्रात् पुनः अतः अन्यतरस्यामिति पुनः स्वीक्रियते। अन्यतरस्यामिति ग्रहणं स्वीक्रियते चेत् इदानीं तु वा इति एकेन वाग्ग्रहणेन तद्धितप्रत्ययस्य वैकल्पिकत्वम् उक्तं। पुनः वाग्ग्रहणेन इदानीं समासोऽपि भवति इति साध्यते। यतोहि वा इति विकल्पः अस्ति इति कारणेन सर्वं भवति इति वक्तुं न शक्यते। तस्मिन् विषये यत् प्राप्तं तदेव विकल्प्यते। बहु किमपि तत्र बोधयितुं यदि इष्यते तत्सर्वं वाग्ग्रहणेन कर्तुं न शक्यते। अतः पुनः अन्यतरस्यां ग्रहणं तत्र स्वीक्रियते। तेन इतोपि वैकल्पिकं रूपं नाम समासः अपि भवति। अतः उपगोः अपत्यम् उपग्वपत्यम् औपगवः एवं रूपेण समाने अर्थे तत्र उदाहरणत्रयं भवति इति तात्पर्यम्। तदेव इदानीं तत्त्वबोधिन्यामपि ननु अपवादत्वात् तद्धितः समासं नित्यं बाधेत। ननु प्रश्नः क्रियते अपवादत्वात् तद्धितः समासं नित्यं बाधते खलु। तर्हि इदानीं षष्ठी समासः भवितुं न शक्यते खलु, तद्धितप्रत्ययः एव करणीयः खलु इति चेत् पुनः तत्र बालमनोरमायां तथा उक्तं न च तद्धितस्य वैकल्पिकत्वात् पक्षे सोऽपि भविष्यति इति वाच्यं। तद्धितप्रत्ययः वाग्ग्रहणेन वैकल्पिकः, तर्हि तद्धितप्रत्ययो न भवति चेत् समासः अपि भवितुं शक्यते खलु इति चेत् न च एवं वक्तुं न शक्यते। यत्र उत्सर्गापवादौ महाविभाषया विकल्प्येते यत्र उत्सर्गापवादौ नाम समासः एवं तद्धितप्रत्ययश्च उत्सर्गापवादौ महाविभाषया विकल्प्येते। तत्र विभाषा इति महाविभाषाधिकारो वर्तते। अतः तया महाविभाषया यत्र समास तद्धितौ विकल्प्येते तत्र अपवादेन विनिर्मुक्ते तर्हि कः करणीयः इत्युक्ते तद्धितः करणीयः अपवादत्वात् इति उक्तं। तर्हि अपवादत्वात् तद्धितः भवति चेत् उत्सर्गः विनिर्मुक्तः, उत्सर्गः मुक्तः। अतः अपवादेन विनिर्मुक्ते उत्सर्गे पुनः उत्सर्गः न प्रवर्तते इति। तद् पारे मध्ये षष्ठ्या वा इति वाग्ग्रहणेन एव ज्ञापितं। तत्रापि विभाषा इति अधिकारो वर्तते। पुनः पारे मध्ये षष्ठ्या वा इति पुनः वाग्ग्रहणम् उक्तं। तेन किं ज्ञायते इत्युक्ते तत्र विभाषाधिकारः अस्ति चेदपि तत्र एकमेव रूपं स्यात्। अतः तद्बाधनार्थं तत्र नाम उत्सर्गे बाधिते अपवादः एकः एव प्रवर्तेत। अपवादः तु भवत्येव, पुनः उत्सर्गः अपि प्रवर्तेत इति हेतोः तत्र पुनः वाग्ग्रहणम् उक्तं। तद्वदत्रापि
उत्सर्गापवादौ प्रवृत्तौ महाविभाषया तत्र विकल्पः अपि कृतः। पुनः किं करणीयम् इति चेत् अपवादेन विनिर्मुक्ते तत्र पुनः उत्सर्गः न प्रवर्तते इति उच्यते। अतः पुनः उत्सर्गः न भवेत्। उत्सर्गः न भवति चेत् अत्र षष्ठी समासः न भवेत्। तदर्थं तत्र यथा वाग्ग्रहणम् उक्तम् अत्रापि पुनः इदानीं अन्यतरस्यामिति ग्रहणं स्वीकृत्य समासः अपि साध्यते। अन्यथा तत्र उत्सर्गे विनिर्मुक्ते अपवादेन पुनः उत्सर्गः न स्यात्। अत्र उत्सर्गः अपि आवश्यकः पुनः भवेत्। उत्सर्गः भवति चेत् उपग्वपत्यमिति समासोऽपि भवति इति तात्पर्यम्। अतः उपगोः अपत्यम् औपगवः उपग्वपत्यम् इति त्रीणि रूपाण्यपि भवन्ति इति तात्पर्यम्। अनन्तरं जातित्वान्नीश् औपगवी इति मूले लिखितम्। बालमनोरमायां जातित्वादिति अपत्यार्थकाणन्तस्य औपगवशब्दस्य गोत्रञ्च चरणैः सह इति जातित्वात् नीश् इत्यर्थः। तत्र जातिवाचकशब्दः भवति औपगवशब्दः। अतः औपगवशब्दात् तत्र स्त्रीलिङ्गे उपगोः अपत्यं स्त्री इति अस्ति। तर्हि औपगवी इति रूपं भवति। यदि उपगोः अपत्यं पुमान् इति अस्ति तर्हि औपगवः इति रूपं। तत्र पुल्लिङ्गे इदानीं क्लेशो नास्ति। स्त्रीलिङ्गे किं रूपम्? औपगवा इति भवति वा औपगवी इति भवति वा किं भवति इति चेत् तत्र जातेरस्त्रीविषयादयोपधात् इति सूत्रेण स्त्रीलिङ्गे विवक्षिते जातित्वात् नीश् भवति। जातेः अस्त्रीविषयात् अयोपधात् जातिवाची यन्न च स्त्रियां नियतमयोपधं तदन्तात् प्रातिपदिकात् स्त्रियां नीश् स्यात् इति उक्तम्। तत्र तर्हि जातेः इति उक्तं। जातिवाचकशब्दः कः? जातिः इत्युक्ते का? तत्र कौमुद्यां आकृतिग्रहणाजातिः लिङ्गानाञ्चन सर्वभाक् सकृदाख्यातनिर्ग्राह्य गोत्रञ्च चरणैः सह इति उक्तम्। आकृतिग्रहणाजातिः लिङ्गानाञ्चन सर्वभाक् सकृदाख्यातनिर्ग्राह्य तावत्पर्यन्तम् अस्माकं सम्बन्धो नास्ति। गोत्रञ्च चरणैः सह इति। तत्र गोत्रवाचकशब्दः यः भवति नाम गोत्रार्थे यः शब्दः निष्पन्नो भवति तस्यापि जातिवाचकत्वम् अस्ति इति जातिसंज्ञा तत्र उक्ता। जातिः इत्युक्ते मनुष्यजातिः ब्राह्मणादिजातिः एवं रूपेण तत्र तावन्मात्रं नास्ति। अपि तु गोत्रञ्च चरणैः सह इति शास्त्रीयमपि जातिलक्षणं किञ्चित् उक्तम्। तेन जातिलक्षणेन अत्र औपगव शब्दः अपि जातिवाचको भवति। यतोहि उपगोः गोत्रापत्यम् इत्यर्थे तस्यापत्यमिति सूत्रेण तत्र तद्धितप्रत्ययः उक्तः, अण्प्रत्ययः उक्तः। अतः अयम् औपगव इति शब्दः अण्प्रत्ययान्तः जातिवाचको वर्तते। जातिवाचकः अस्ति इति कारणेन जातेरस्त्री इति सूत्रेण ङीष् भवति। विभक्तिकार्ये औपगवी इति रूपं भवति। अतः जातिवाचकत्वात् तत्र जातिवाचकत्वं कथम् इत्युक्ते गोत्रञ्च चरणैः सह इति जातिलक्षणे यदुक्तं तेन अत्र जातिवाचकत्वं भवति। तेन औपगवी इति रूपं सिद्ध्यति इति बालमनोरमायामस्ति। तत्त्वबोधिन्यां तावत् जातित्वादिति गोत्रञ्च चरणैः सह इत्यनेन इति शेषः। प्राचातु
अनन्तत्वात् ङीप् इत्युक्तम्। तत्र प्राग्भिः प्राचीनैः वैयाकरणैः किमुक्तम्? औपगवी इति रूपं तु भवति, परन्तु ङीष् नास्ति। किं भवति तर्हि? ङीप् इति उक्तं। कथं? तत्र तैः टिड्ढाणं वयसद्दघ्नमात्रतय ठक्ठन् कन्वरपः टिड्ढाणन् अण् इति अस्ति खलु। अयम् औपगव इति शब्दः अणन्तः अस्ति। अतः अण्णन्तात् औपगव इति शब्दः स्त्रीलिङ्गे ङीप् भवति। यतोहि अण्णन्तात् ङीप् उक्तः एव। अतः तद्व्याख्यातृभिः नाम अनन्तत्वात् ङीप् इति उक्तं प्राग्भिः। तस्य व्याख्यानं व्याख्यातृभिः किं कृतम् इत्युक्ते केन सरि ङीप् इति चेत् ऋढाणन् इत्यनेन इत्युक्तम्। तदुभयमपि नाम अनन्तत्वात् ङीप् तद्व्याख्यातृभिः इत्यादिकं यदुभयमपि गोत्राद्योन्यस्त्रियाम् इति सूत्रस्थभाष्यानुरोधेन गोत्राद्योन्यस्त्रियाम् इति अग्रे सूत्रम् आगमिष्यति। तेन तस्मिन् सूत्रभाष्ये तत्र भाष्यकारेणापि तत्र विचारः कृतः। नाम अनन्तत्वाग्नीप् इति विचारः तत्र उक्तः। अतः भाष्यानुरोधेन भाष्य अनुकूलेन तत्र एवं रूपेण प्राग्भिः तत्र व्याख्यातम् इति उच्यते। गोत्रञ्च चरणैः सह इत्यत्र कृत्रिमं गोत्रमेव गृह्यते, न तु अपत्यमात्रम् इत्याशयेन प्रवृत्तम् इति बोध्यमित्याहुः। तर्हि कथं तत्र विरोधाभासः? अत्र गोत्रञ्च चरणैः सह इति उक्त्वा ङीष् उच्यते। तत्र भाष्यानुरोधेन तत्र ङीप् इति उच्यते। तर्हि अनयोः सामञ्जस्यं कथम् इति चेत् तत्र गोत्रञ्च चरणैः सह इत्यत्र कृत्रिममेव गोत्रं गृह्यते। कृत्रिमं गोत्रमेव गृह्यते, न तु अपत्यमात्रम्। यदि अपत्यमात्रमिति विवक्ष्यते तर्हि तदा तु गोत्रं नास्ति खलु। तर्हि कः प्रत्ययः भवति इति चेत् अण् प्रत्ययो भवति इति तैः विषयविभागः कृतः। यदि गोत्रत्वमस्ति तर्हि तत्र ङीष् भवति। यदि गोत्रापत्यमिति नास्ति, सामान्यापत्यमिति भवति, तदा तु गोत्रत्वं नास्ति खलु। तर्हि ङीष् कथं भवति? तदा ङीप् भवति इति तत्र भाष्यस्यापि विरोधो नास्ति, प्राचामपि विरोधो नास्ति, इदानीं यदुक्तं ङीष् इति तस्यापि विरोधो नास्ति। अतः यत्र गोत्रमस्ति तत्र ङीष्, यत्र गोत्रं नास्ति केवलम् अपत्यमस्ति तत्र तु ङीप् इति एवं रूपेण तत्र विषयविभागः आचरितः। ओके, अवगतम् एतावत्? प्रश्नः अस्ति वा? महोदय, तत्र पारे मध्ये षष्ठ्या वा इति वागरणेन ज्ञापितम् इति कथं कथ्यते? तत्र उत्सर्गः न प्रवर्तते इति। तदनन्तरम् अत्र अन्यतरस्यां ग्रहणानुवृत्तेः समासोऽपि इति कथ्यते। वा इत्यस्य अर्थः अन्यतरस्याम् इत्यस्य अर्थः समानः वा? वस्तुतः विकल्पार्थ एव, परन्तु एकेन विकल्पेन बहुविधविकल्पाः वक्तुं न शक्याः। एकेन विकल्पेन नाम एकेन वाग्ग्रहणेन एकः एव विकल्पः वक्तुं शक्यः। अपि सिद्ध्यति इति वक्तुं न शक्यते। तन्निमित्तं पुनः वाग्ग्रहणं स्वीकरणीयं। तत् तस्मात् इदानीं वाग्ग्रहणेन तत्र उपगोः अपत्यमिति विग्रहवाक्यमपि भवति इति उक्तं। वाक्याद्वाक्यमिति इति उक्तम्। अस्तु, तर्हि औपगवः इति तद्धितप्रत्यये सिद्धं। तद्धितप्रत्ययावस्ते तत्र वाग्ग्रहणेन उपगोः अपत्यमिति वाक्यमपि सिद्धं, परन्तु अपत्यमिति समासः अपि आवश्यकः। तत् कथं सिद्ध्यति? यतोहि वाग्ग्रहणेनैव सर्वं साधयितुं न शक्यते। वाग्ग्रहणेन एकः एव विकल्पः साधयितुं शक्यः। तर्हि समासः उपपत्यमिति समासः कथं साधयितुं शक्यः इति चेत् पुनः वा इति तत्र अन्यतरस्याम् इति ग्रहणं स्वीक्रियते। अन्यतरस्यापि सैव अर्थः, विकल्पो
परन्तु तेन विकल्पेन इदानीं समासोऽपि सिद्ध्यति। वस्तुतः समासः बाधितः, तद्धितप्रत्ययेन बाधितः। इदानीं यथा तत्र पारे मध्ये इति वाग्ग्रहणेन ज्ञापितमस्ति, तत्र अपवादः उत्सर्गं बाधते। निर्मुक्ते उत्सर्गः न प्रवर्तते इति उक्तं खलु। अतः इदानीं प्रवर्तेत। केवलम् औपगवः उपगोः अपत्यमिति रूपद्वयमेव स्यात्। तृतीयमपि रूपम् अस्ति समासः। सः कथम् इत्युक्ते पुनः दैवयज्ञ इत्यादि सूत्रेण अन्यतरस्याम् इति अनुवर्त्य इदानीं समासोऽपि सिद्ध्यति इति उक्तम्। एतादृश सुविधा वर्तते, सौविध्यमस्ति, तत्रैव रूपत्रयं भवति। धन्यवादः। आग्रहणेन एकं कार्यं तेन कृतम्। उपगोहपत्यमिति वाक्यमपि भवति इति वाग्ग्रहणेन साधितं, तस्य कार्यं समाप्तम्। इदानीम् उपगपत्यमिति समासोऽपि भवेत्, सः समासः कथं सिद्ध्यति? अतः पुनः ग्रहणेन उपगो तु जातं, तस्य कार्यं सम्पन्नं। तर्हि कथं पुनः अन्यतरस्याम् इति अनुवृत्य तत्र समासोऽपि भवति इति उक्तं। नाम यद्यपि उत्सर्गः बाधितः, समासः बाधितः तेन, तथापि अन्यतरस्याम् इति अनुवर्तनेन भवति इति तात्पर्यम्। ओके, इदानीं तत्र कानिचन उदाहरणानि पूर्वमपि उक्तान्येव। तदा तु अपत्यादि साधारणप्रत्ययाः, साधारणार्थकप्रत्ययाः इति उक्तम्। इदानीं तत्र अपत्यार्थः दर्श्यते। आश्वपतः, अश्वपतेः अपत्यम् आश्वपतः इति अश्वपत्यादिभ्यो अण् इति अपत्यार्थे एव अण् प्रत्यये आश्वपतः इति रूपम्। तथैव तत्र दितेः अपत्यं दैत्यः इति भवति। तत्र पुनः दैतः वा दैतिः वा न भवति। किमर्थम् इत्युक्ते दित्तदित्यादित्य इति विशिष्य तत्र ण्यप्रत्ययविधानात् अपत्यार्थे एव दैत्यः इति भवति। एवमेव औत्सः, उत्सादिभ्यो इति उत्सस्य अपत्यम् औत्सः इति इञ् प्रत्ययो भवति, अञ् प्रत्ययो भवति अपत्यार्थे एव। एवं स्त्रैणः इति स्त्रियाः अपत्यम् इति स्त्रीपुंसाभ्यां नञ् भवनादिति तत्र स्तञ् प्रत्यये नञ् प्रत्यये च स्त्रैणः पौंस्नः, पुंसः अपत्यमिति पौंस्नः इत्यपि सिद्ध्यते। एवञ्च स्त्रैणः पौंस्नः इति तत्र रूपद्वयमपि तेन सूत्रेण, परन्तु अर्थस्तावत् तस्यापत्यमिति। प्रत्ययस्तावत् नञ् प्रत्ययौ, यतोहि विशिष्य तेन सूत्रेण उक्तत्वात् इति अत्र सामान्यरूपेण अर्थस्तावत् तस्यापत्यमिति, परन्तु विशिष्टाः प्रत्ययाः तत्र भिन्नाः उक्ताः। अत एव तस्यापत्यमित्यत्र किम् उक्तम्? उक्ताः वक्ष्यमाणाश्च प्रत्ययाः इति उक्तम्। तदा तस्यापत्यमिति कदापि स्वीकर्तुं शक्यते, परन्तु प्रत्ययस्तावत् तेन सूत्रेण यः यः उक्तः विशिष्टः स एव भवति। यत्र विशिष्टप्रत्ययो नास्ति तत्र तस्यापत्यमिति सूत्रेण अण् भवति, तावदेव। तदैव उत्सर्गशेष एवासौ वृद्धान्यस्य प्रयोजनम् इति उक्तम्। अस्तु, इदानीम् आश्वपतः इति अश्वपतेः अपत्यमिति विग्रहः पत्युत्तरपदलक्षणं ण्यं बाधित्वा अश्वपत्यादिभ्यश्च इति अणिति भावः इत्यादित्यादित्यपत्युत्तरपदान्यः इति तत्र अश्वपति इति पत्युत्तरपदः अस्ति शब्दः, तथापि तत्र ण्यप्रत्ययं बाधित्वा गणपाठः कृतः विशिष्टः इति कृत्वा तत्र आश्वपतः इत्येव भवति अण् प्रत्ययः। एवमेव दैत्यः इति दितेरपत्यमिति विग्रहः दित्यदित्यादित्य इति ण्यः अणपवादः इति पूर्वमेव उक्तम्। औत्सः इति उत्सः नाम कश्चित् महर्षिः, तस्य अपत्यमिति विग्रहः। उत्सादिभ्योऽञ् इञाद्यपवादः अत इञ्नित्याद्यपवादः वर्तते। नो चेत् उत्स इति अकारान्तः अस्ति, अत इञ् इति इञ् स्यात्, तर्हि औत्सः इति न भवति। अतः उत्सादिगणे
अयं शब्दः अस्ति तेन अञ्प्रत्ययो भवति औत्सः इत्येव रूपम्। तर्हि अञ्प्रत्ययस्य अण्प्रत्ययस्य च कः भेदः इति चेत् स्वरे भेदः इति उक्तं। स्वरे विशेषः स्वरभेदः वर्तते। अतः अञ् इत्यस्य च वैलक्षण्यमस्ति, रूपे तावत् वैलक्षण्यं नास्ति। एवमेव स्त्रैणः पौंस्नः इति स्त्रियाः अपत्यं, पुंसोपत्यमिति विग्रहः। स्त्रीपुंसाभ्याम् इति नञ्स्नञौ अणोपवादः सामान्यमेव। एवम् इदानीं तत्त्वबोधिन्यां सूत्रस्थान् महोत्सर्गान् क्रमेण उदाहरति। महोत्सर्गान् इत्युक्ते अपत्यादिषु अर्थेषु एतानि रूपाण्येव भवन्ति इति। आश्वपत इत्यादि। औत्सः इति उत्सः प्रस्रवणं वारि प्रवाहो निर्झरो झरः इति अमरः। उत्सः प्रस्रवणं वारी, उत्सः नाम कः? प्रस्रवणं वारी इति उक्तं। नाम प्रवाहः, निर्झरः, झरः यदि यथा फाल्स् इत्यादिषु यथा तत्र जलं पतति तस्य तत्र उत्सः इति उच्यते। तर्हि उत्सः इति प्रवाहस्य, निर्झरस्य अथवा झरस्य, अपत्यस्य च कः सम्बन्धः? तस्य किम् अपत्यं भवितुमर्हति वा? प्रवाहस्य अपत्यम् इति वक्तुं शक्यते, प्रवाहस्य अपत्यं पुमान् इति वक्तुं शक्यते। तर्हि उत्सस्य अपत्यार्थस्य च कः सम्बन्धः? तदेव उच्यते तस्य अपत्येन योगस्तु। तस्य इत्युक्ते उत्सस्य अपत्येन योगस्तु, अपत्येन सम्बन्धस्तु गाङ्गेयः भीष्मः इतिवत्। तो गङ्गायाः अपत्यं पुमान् गाङ्गेयः इति उच्यते खलु। शुभ्रादित्वाढ्यः उच्यते, गाङ्गेयः इति उच्यते। गङ्गायाः भीष्मस्य च कः सम्बन्धः इति चेत् तत्र गङ्गायां सा माता तत्र अपत्यं त्यक्तवती, भीष्मं त्यक्तवती। गङ्गा पालितवती इति कारणेन सा पालितमाता भवति। अतः गङ्गायाः अपत्यं पुमान् गाङ्गेयः भीष्मः। अतः गङ्गायाः यथा एवं रूपेण सम्बन्धः भीष्मस्य अपत्यत्वेन सम्बन्धः, तद्वदेव उत्सस्य, उत्सः अपि कदाचित् तत्र प्रवाहे त्यक्तः इति मन्ये। तर्हि तत्र उत्सस्य अपत्यं पुमान् एवं रूपेण औत्सः इति रूपं तत्र साधयितुं शक्यः। अतः प्रवाहस्य अपत्यार्थस्य च एवं रूपेण गाङ्गेयः भीष्मः इतिवत् सम्बन्धः वक्तव्यः। अन्यथा उत्सस्य अस्य च सम्बन्धो नास्ति इति एकः विषयः। अपरः विषयः उच्यते उत्सः इति कश्चित् महर्षिरेव अस्ति। तत्र वा प्रवाहः इति न, प्रवाहः इत्यर्थः अपि अस्ति इति एकः विचारः। अपरः विचारः उत्सः इति कस्यचित् महर्षेरेव नाम, तस्य अपत्यमिति वक्तुं शक्यते, कोऽपि क्लेशः नास्ति इति तत्र उभयथापि विचारः कृतः। एकः विचारः बालमनोरमायामस्ति, अपरः विचारः तत्त्वबोधिन्यां वर्तते इति कारणेन तत्र उभयथापि वक्तुं शक्यते। तत्र कोशे वर्तते तत्र बालमनोरमायाम् उत्सः कश्चित् इति उक्तम्। उत्सः उत्सः कश्चित्, उत्सः कश्चित् महर्षिः इत्यर्थः। अतः तस्य अपत्यमिति सुलभं, तत्र अपत्येन सह सम्बन्धः सुलभः, कोऽपि क्लेशो नास्ति। परन्तु तत्त्वबोधिन्यां किम् उक्तम्? अपरः विचारः उक्तः, उत्सः प्रस्रवणं वारि प्रवाहो निर्झरो झरः इति उक्तं। तर्हि तत्र उत्सः इत्यस्य अपत्यस्य च कः सम्बन्धः इत्युक्ते गाङ्गेयः भीष्मः इतिवत् तत्र सम्बन्धः वक्तव्यः इति। इदानीं अपत्यं पौत्र प्रभृति गोत्रम् इति। One small doubt, sir. You see, now प्रथमात् वा इति वा ग्रहणम् अस्ति चेत् अपि once apavada has been
has moved this thing, you can't bring it back. Now, Pare Madhye Sashtya Va, Tatra also Va is there, but both Sashti also is allowed, and this Pare Ganga is also allowed. How come? तत्र तदेव तत्र विभाषाधिकारः अस्ति, अतः वस्तु सिद्धं। Okay. Already विभाषाधिकारः also. तत्रापि महाविभाषाधिकारः अस्ति, अतः वस्तुकल्पनेव सिद्धं। तथापि पुनः वाग्रहणमुक्तं। तेन किं सिद्ध्यति इत्युक्ते तत्र तद् उभयथापि भवति इति। धन्यवादः। अत्र किम् अस्ति, तत्र वा इति ग्रहणेन तत्र उक्तं खलु मूलेव, नाम कौमुद्यां न तत्त्वबोधिन्यां वा उभयत्रापि उक्तम्, अपवादेन मुक्ते उत्सर्गः न प्रवर्तते इति वाग्रहणेन ज्ञापितमिति। तत् अपवादेन एकवारम् उत्सर्गः मुक्तश्चेत् पुनः कथं प्रवर्तते, न प्रवर्तते खलु, अतः पुनः वाग्रहणमुक्तं। वाग्रहणेन किं भवति, तत्र पुनः भवति, अतः उभयथापि रूपं तत्र उक्तं। तद्वत् अत्रापि इदानीं महाविभाषाधिकारेण उत्सर्गेण अपवादेन उत्सर्गे विनिर्मुक्ते पुनः उत्सर्गः कथं प्रवर्तते इति प्रश्ने सति पुनः अन्यत्रस्यां ग्रहणमिति अनुवृत्तं तद्धितप्रकरणे। समासप्रकरणे पारे मध्ये षष्ठ्या वा इति उक्तं, तद्धितप्रकरणे कथम् इति चेत् अत्र अन्यत्रस्यामिति अनुवृत्त्या समासोऽपि भवति इति तृतीयमपि उदाहरणं साधितं, नो चेत् उदाहरणद्वयमेव स्यात्। अर्थः ततः अत्र वाक्यत्रयम् अनेन अन्यतरस्यामिति ग्रहणानुवृत्त्या एव, नो चेत् केवलम् उदाहरणद्वयमेव स्यात्। यथा पारे मध्ये षष्ठ्या वा इति स्थितिः तथैव अत्रापि स्थितिः, केवलम् उदाहरणद्वयं, परन्तु अत्र उदाहरणत्रयमपि साधनीयमस्ति, तन्निमित्तं पुनः अन्यतरस्यामिति स्वीकृतम्। अतः महाविभाषाधिकारः सर्वत्र अस्ति, तथापि वा इति उक्तं, तेन तत्र उदाहरणद्वयं साधितम्। अत्र तु उदाहरणत्रयं साधनीयं, तत् कथम् इत्युक्ते अन्यतरस्यामिति अनुवृत्त्या। अतः वा इति उक्तं चेत् बहुविधविकल्पाः भवन्ति इति नास्ति। ओके, इतोपि सम्यक्, उत्तमः प्रश्नः। इदानीम् अपत्यं पौत्रप्रभृति गोत्रम्। गोत्रमिति इदानीम् एतावता बहुधा श्रुतं। किं तद् गोत्रम् इत्युक्ते पौत्रप्रभृति अपत्यं, पौत्रप्रभृति पुत्रं परित्यज्य पौत्र नाम तृतीयं सन्तानं यदस्ति ततः तत्र गोत्रसंज्ञा भवति। तदपि अपत्यत्वेन विवक्षितं नाम सन्तानत्वेन विवक्षितं पौत्रादि। कथं किमर्थम् एवम् उक्तमिति व्याख्याने अस्ति अग्रे। नाम अपत्यत्वेन सन्तानत्वेन नाम तत् सन्ततिः इत्यर्थे, यतोहि पौत्रः अपि सन्ततिः भवति। यद्यपि साक्षात् तत्र सन्तानं नास्ति, साक्षात् अपत्यं नास्ति, तथापि सन्ततिः वंशः इति वदामः खलु, तद्वत् इदानीं पितामहः पिता तस्य पुत्रः पुनः तस्य पुत्रः एवं रूपेण तद् सन्तानं भवति। तदा अपत्यम् इत्यस्य अयमर्थः अत्र विवक्षितः। अपत्यं नाम सामान्यापत्यं, तत्र सर्वेपि अन्तरापत्यं भवति, गोत्रापत्यं भवति, युवापत्यं भवति, तत्सर्वम् अपत्यत्वेन स्वीक्रियते। तर्हि गोत्रापत्यं नाम किं, युवापत्यं नाम किम्, अनन्तरापत्यं नाम किम्, एवं रूपेण विचारे सति तत्र भिन्नभिन्नः सन्दर्भः भवति। अनन्तरापत्यम् इत्युक्ते इदानीं कश्चित् गर्गः अस्ति, तस्य साक्षात् अपत्यं भवति गार्गिः, नाम स एव अनन्तरापत्यं भवति। गर्गस्य गोत्रापत्यम् इति वदामः, तर्हि गार्ग्यः इति गर्गादिभ्यो यन्यति गोत्रापत्ये यन् भवति गार्ग्यः इति। गर्गस्य युवापत्यम् इति वदामः, तर्हि पुनः यजनोश्च इति फक्कि
कार्ग्यायणः कात्यायनः एवं रूपेण भवति। नाम युवापत्यं नाम चतुर्थापत्यम्। एवं रूपेण अनन्तरापत्यं गोत्रापत्यं युवापत्यम् इति क्रमेण तत्र उच्यते। गोत्रापत्यं नाम किम् इत्युक्ते तृतीयं पौत्रप्रभृति यदुक्तं तस्य पौत्रादीनां गोत्रसंज्ञा भवति इति। अपत्यत्वेन विवक्षितं अपत्यं नाम अपत्यत्वेन विवक्षितं पौत्रप्रभृति पौत्रादीनाम् इति तात्पर्यम्। अपत्यत्वेन विवक्षिताः ये पौत्रादयः सन्ति तेषां गोत्रसंज्ञा भवति। गोत्रं गोत्रम् इति यथा भारद्वाजगोत्रम् इति वदामः। युवसंज्ञा तु सर्वत्र न भवति, तस्य विशेषः अस्ति, अग्रे वदिष्यामि। गोत्रसंज्ञा तु पौत्रप्रभृत्यारभ्य इदानीम् एतावत्पर्यन्तं ये वयं भारद्वाजगोत्रीयाः गौतमगोत्रीयाः एवं रूपेण वदन्ति खलु, तत्र आत्रेयाः एवं रूपेण वदन्ति। तत्र कारणम् एतदेव, तत्र मूलपुरुषः भरद्वाजः, मूलपुरुषः वसिष्ठः, विश्वामित्रः यत्किमपि जमदग्निः। अनन्तरं तत्र तृतीय सन्तानादारभ्य गोत्रं गोत्रम् इति व्यवहारो भवति। तदेव अस्ति। एवञ्च अपत्यम् अपत्याधिकारात् सिद्धे पुनरपत्यग्रहणं व्यर्थमित्यतः। तस्यापत्यमिति अधिकारः अस्ति खलु, पुनः अत्र अपत्यं पौत्र इति किमर्थम् इति चेत् तत्र अपत्यत्वेन विवक्षितम् इति एवं रूपेण पुनः अपत्यग्रहणम् उक्तम्। अपत्यत्वेन विवक्षितम् इत्युक्ते पौत्रत्वादिना विवक्षितानां पौत्रादीनां न गोत्रसंज्ञा। इदानीं पौत्रत्वादिना पौत्राः विवक्ष्यन्ते, न तु अपत्यत्वेन। इदानीं पौत्रादयः अयं मम पौत्रः इति पौत्रत्वेन विवक्ष्यते चेत् तत्र गोत्रसंज्ञा न भवति। पौत्रादीनाम् अपत्यत्वेन यदा विवक्षा भवति, अपत्य इत्युक्ते एषा सन्ततिः इति, तत्र सा पौत्रा भवतु प्रपौत्रा भवतु कोऽपि वा भवतु, अपत्यत्वेन यदा विवक्षा भवति तदा एव गोत्रसंज्ञा भवेत्। पौत्रत्वेन विवक्षा अस्ति चेत्, प्रपौत्रत्वेन विवक्षा अस्ति चेत् गोत्रसंज्ञा न भवेत्। तन्निमित्तं तत्र पुनः अपत्यग्रहणेन अपत्यत्वेन विवक्षिते इति उक्तम्। अपत्यत्वेन विवक्षितं पौत्रप्रभृति गोत्रं भवति इति, तस्य तात्पर्यं तदस्ति। सन्ततिर्गोत्रजननकुलान्यभिजनान्वयौ इति कोशतः गोत्रशब्दस्य सन्ततिवाचकत्वात् पुत्रस्यापि गोत्रत्वे प्राप्ते पौत्रादिग्रहणादिह शास्त्रे पुत्रस्य न गोत्रत्वम्। गोत्रशब्दस्य सन्ततिवाचकत्वात् पुत्रस्यापि गोत्रत्वं प्राप्तं, यतोहि पुत्रः अपि सन्ततिरेव खलु। तदा गोत्रत्वे प्राप्ते पौत्रादिग्रहण पौत्रप्रभृति इति उक्तं खलु, अतः तत्र शास्त्रे तावत् पुत्रस्य गोत्रसंज्ञा न भवति, पौत्रप्रभृत्येव गोत्रसंज्ञा भवति शास्त्रीयमिति। शास्त्रे तावत् अयं विचारः अस्ति, अग्रे दीर्घः, तत् श्वः। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपां तां शारदां प्रणमाम्यहम्। सा